अथ श्रीसुब्रह्मण्यकवचस्तोत्रम्। अस्य श्रीसुब्रह्मण्यकवचस्तोत्रमहामन्त्रस्य ब्रह्म ऋषिः, अनुष्टुप् छन्दः, श्रीसुब्रह्मण्यो देवता। ॐ नम इति बीजं, भगवत इति शक्तिः, सुब्रह्मण्यायेति कीलकम्। सुब्रह्मण्यप्रसादसिद्ध्यर्थे जपे विनियोगः। सां अङ्गुष्ठाभ्यां नमः, सीं तर्जिनीभ्यां नमः, सूं मध्यमाभ्यां नमः, सैं अनामिकाभ्यां नमः, सौं कनिष्ठकाभ्यां नमः, सः करतलकरपृष्ठाभ्यां नमः। सां हृदयाय नमः, सीं शिरसे स्वाहा, सूं शिखायै वषट्, सैं कवचाय हुं, सौं नेत्रत्रयाय वौषट्, सः अस्त्राय पट्, भूर्भुवः सुवरोमिति दिग्बन्धः। ध्यानम्। सिन्दूरारुणमिन्दुकान्तिवदनं केयूरहारादिभिः दिव्यैराभरणैर्विभूषिततनुं स्वर्गादिसौख्यप्रदम् अम्भोजाभयशक्तिकुक्कुटधरं रक्ताङ्गरागोज्ज्वलं सुब्रह्मण्यमुपास्महे प्रणमतां भीतिप्रणाशोद्यतम्। सुब्रह्मण्योऽग्रतः पातु सेनानी पातु पृष्ठतः, गुहो मां दक्षिणे पातु वह्निजं पातु वामतः, शिरः पातु महासेनः स्कन्दो रक्षेल्ललाटकम्, नेत्रे मे द्वादशाक्षश्च श्रोत्रे रक्षतु विश्वभृत्, मुखं मे षण्मुखः पातु नासिकां शङ्करात्मजः, ओष्ठौ वल्लीपतिः पातु जिह्वां पातु षडाननः, देवसेनापतिर्दन्तान् चुबुकं बहुलात्मजः, कण्ठं नारकजित् पातु बाहुद्वादशबाहुमान्, हस्तौ शक्तिधरः पातु वक्षः पातु शरोद्भवः, हृदयं वह्निभूः पातु कुक्षिं पात्वम्बिकासुतः, नाभिं शम्भुसुतः पातु कटिं पातु हरात्मजः, ऊरु पातु गजारूढो जानो मे जानवीसुतः, जङ्घे विशाखो मे पातु पादौ मे शिखिवाहनः, सर्वाण्यङ्गानि भूतेशः सर्वधातुंश्च पावकीः, सन्ध्याकाले निशीथिन्यां दिवा प्रातर्जलेऽग्निषु दुर्गमे च महारण्ये राजद्वारे महाभये तुमुलेरण्यमध्ये च सर्वदुष्टमृगादिषु चोरादिसाध्वसे भेद्ये ज्वरादिव्याधिपीडने दुष्टग्रहादिभीतौ च दुर्निमित्तादिभीषणे अस्त्रशस्त्रनिपाते च पातु मां क्रौञ्चरन्धकृत्। यः सुब्रह्मण्यकवचम् इष्टसिद्धिप्रदं पठेत् तस्य तापत्रयं नास्ति, सत्यं सत्यं वदाम्यहम्। धर्मार्थी लभते धर्ममर्थार्थी चार्थमाप्नुयात्, कामार्थी लभते कामं मोक्षार्थी मोक्षमाप्नुयात्। यत्र यत्र जपेद्भक्त्या तत्र सन्निहितो गुहः, पूजाप्रतिष्ठाकाले च जपकाले पठेदितम्, तेषामेव फलावाप्तिः महापातकनाशनम्। यः पठेत् शृणुयाद्भक्त्या नित्यं देवस्य सन्निधौ। इति कुमारतन्त्रे कौशिकप्रश्ने महासंहितायां सुब्रह्मण्यकवचं समाप्तः।